नमस्ते भगिनी। नमस्ते अथ भगिनि। श्रीमन्नारायणीयम् अष्टषष्टितमं दशकं गोपीनां भगवत्समागमादिवर्णनम् तव विलोकनात् कृष्ण गोपिका जनाः प्रमदसङ्कुलाः कृष्ण पङ्कजेक्षण अमृतधारया कृष्ण सम्प्लुता इव स्तिमिततान्तधूल कृष्ण त्वत्पुरोगदाः तिमिततान्तधूः कृष्ण स्तिमित स्तिमिततान्तधुः कृष्ण त्वत्पुरोगदाः तदनु काञ्चन कृष्ण त्वत्कराम्बुजं सपति गृह्णति कृष्ण निर्विशङ्कितं घनभयोधरे कृष्ण सन्निधाय सा पुलकसंवृता कृष्ण तस्तुषी चिरम् तव विभो परा कृष्ण कोमलम्बुजं निजगलान्तरे कृष्ण पर्यवेष्टयत् कलसमुद्गतं कृष्ण प्राणमारुतं प्रतिनिरुन्धतीव कृष्ण अतिहर्षुला अपकतत्रपा कृष्ण कापि कामिनी तव मुखाम्बुजात् कृष्ण पूगचर्वितम् प्रतिगृह्य तत् कृष्ण वक्त्रपङ्कजे निदधति कथा कृष्ण पूर्णकामताम् विकरुणो वने कृष्ण संविहाय माम् अपकतोऽसिका कृष्ण त्वामिह स्पृशेत् इति सरोषया कृष्ण तावदेकया सजल स- सज्जललोचनं कृष्ण वीक्षितो भवान् इति मुदाकुलः कृष्णवल्लवी जनैः सममुपागतः कृष्ण यामुने तटे मृत्युकुचां परैः कृष्णकल्पितासने घुसृणभासुरे कृष्णपर्यशोभताः कतिविधा कृपा कृष्ण केऽपि सर्वतः धृतदयोदयाः कृष्ण केचिदाश्रिते कतिचिदीदृशा कृष्णमादृशेष्वपीत्यभिहितो भवान् कृष्णवल्लवी जनैः अयि कुमारिका राधे नैव शङ्क्यतां कठिनतामयि राधे प्रेम कातरे मयि तु चेतसो राधे वोनुवृत्तये कृतमितं मयेति राधे ऊचिवान् भवान् अयि निशम्यतां राधे जीववल्लभाः प्रियतमो जनो राधे नेदृशो मम तदिह रम्यतां राधे रम्ययामिनीष्वनुपरोधमिति राधे आलपो विभो इति किराधिकं कृष्णमोदमेदुरैः व्रजवधूजनैः कृष्ण साकमारमन् कलितकौतुकः कृष्णरासखेलने गुरुपुरीपते कृष्ण पाहि मां गदात् इति श्रीमन्नारायणीये गोपीनां भगवत्समागमादिवर्णनं नाम अष्टषष्टितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते धन्यवादः। सेकेंड श्लोक फोर्थ पाद भगिनि। पुलक पुलकसंवृता कृष्णतस्थुषी चिरम् संवृता कृष्ण, and you are missing the anuswara. संवृता कृष्ण. ओके Okay, fourth shloka, third pada. प्रतिगृह्य तत् कृष्ण प्रतिगृह्य तत्. one more time sorry प्रतिगृह्य तत्. Ha is also complete. It's not half okay. ha. Full ha. And then ya you have to give ditvam. प्रतिगृह्य तत्. प्रतिगृह्य तत् practice on it. Seventh shloka, third pada. कतिचिदीदृशाः oh no visarga there no Visarga, you have to add visarga.
कतिचिदीदृशाः कृष्णमादृतेष्वपि त्यभिहितो मादृशेष्वपि त्यभिहितो भवान् कृष्णवल्लभी जनैः. That's all, Bhagini. धन्यवादः. धन्यवादः. नमस्ते भगिनी. नमस्ते भगिनी. अथ श्रीमन्नारायणीयम् अष्टषष्टितमं दशकं गोपीनां भगवत्समागमातिवर्णनम्. तव विलोकनात् कृष्णा गोपिका जनाः प्रमदसङ्कुला कृष्णा पङ्कजेक्षण अमृतधारया कृष्णा सम्प्लुता इव स्तिमिततान्तधुष्कृष्णा त्वत्पुरोगताः तदनु काचन कृष्णा त्वत्कराम्बुजम् सपति गृह्णति कृष्णा निर्विशङ्कितम् घनपयोधरे कृष्णा सन्निधाय सा पुलकसंवृता कृष्णा तस्थुषीचिरम् तव विभो परा कृष्णा कोमलं भुजम् निजगलान्तरे कृष्णा पर्यवेष्टयत् गलसमुद्गतं कृष्णा प्राणमारुतम् प्रतिनिरुन्धतीव कृष्णा अतिहर्षुला अपगदत्रपा कृष्णा कापि कामिनी तव मुखाम्बुजात् कृष्णा पूगचर्वितम् प्रतिगृह्य तत् कृष्णा वक्त्रपङ्कजे निदधति कदा कृष्णा पूर्णकामताम् विकर्णो वने कृष्णा संविहाय माम् अपगतोऽसि का कृष्णा त्वामिक स्पृशेत् इति सरोषया कृष्णा तावदेकया सजललोचनं कृष्णा वीक्षितो भवान् इति मुदाकुलै कृष्णा वल्लभी जनैः सममुपागत कृष्णाया मुनितटे ऋतुकुचाम्बरे कृष्णा कल्पितासने कुसृणभासुरे कृष्णा पर्यशोभता प्रतिविधा कृपा कृष्णा केऽपि सर्वतः धृतदयोदया कृष्णा केचिदाश्रिते कतिचिदीदृशा कृष्णा मादृशेष्वपि यभीतो भवान् कृष्णा वल्लभी जनैः अयि कुमारिकारदेनैव शक्यताम् कठिनतामयि राधे प्रेम कातरे मयि तु चेतसो राधेवोऽनुवृत्तये कृतमिदं मयेति राधे योचिवान् भवान् अयि निशम्यतां राधे जीववल्लभाः प्रियतमो जनो राधे नेतृषु मम तदिह रम्यतां राधे रम्ययामिनीष्वनुपरोधमिति राधे आलपो विभो इति गिराधिकं कृष्णामोदमे दुरैः व्रजवधूजनैः कृष्णा साकमारमन् कलितकौतुक कृष्णा रासखेदने गुरुपुरीपते कृष्णा पाहि मां गतात् इति श्रीमन्नारायणीये गोपीनां भगवत्समागमातिवर्णनं नाम अष्टषष्टितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते First shloka, fourth pada, Bhagini. स्तिमिततान्तधुष्कृष्णा Daduh त्वत्पुरोगता Krishna. Daduh Krishna. Daduh Krishna. When you're adding Krishna, it is Daduh Krishna. If you're not adding Krishna, Dadus Tvat Purogataha. Okay, because Visarga followed by Sa will be half Sa. Visarga followed by Ka will be Ha, half Ha. Okay. Third shloka, third pada. गलसमुद्गतं कृष्णा प्राणमारुतम् Okay, fine. Fourth shloka, first pada.
अपगतत्रपा कृष्णा कापि कामिनी. Okay. There was no correction as such. I couldn't hear. Your net connection is not good, Bhagini. You need to check your net connection for next time. Okay. Okay, sorry. I couldn't hear clearly. Sushma Bhagini. Namaste. अथ श्रीमन्नारायणीयम् अष्टषष्टितमं दशकं गोपीनां भगवत्समागमादिवर्णनम् तव विलोकनात् गोपिका जनाः प्रमदसङ्कुलाः पङ्कजे क्षणा अमृतधारया सम्प्लुता इव स्तिमिततान्दधुस्त्वत्पुरोगताः तदनु काचन त्वत्कराम्बुजं सपदि गृह्णति निर्विशङ्कितं घनपयोधरे सन्निधाय सा पुलकसौवृता तस्थुषीचिरम् तव विभो परा कोमलं भुजं निजगलान्तरे पर्यवेष्टयत् गलसमुद्गतं प्राणमारुतं प्रतिनिरुन्धति वाति हर्षुला अपगतत्रपा कापि कामिनी तव मुखाम्बुजात् पूगचर्पितम् प्रतिगृह्य तद्वक्त्रपङ्कजे निदधति गता पूर्णकामताम् विकरुणो वने संविहाय माम् अपगतोऽसि का त्वामिह स्पृशेत् इति सरोषया तावदेकया सजललोचनौ वीक्षितो भवान् इति मुदा कुलैर्वल्लवीजनैः सममुपागतो यामुने तटे मृदुकुचाम्बरैः कल्पितासने खुसृणभासुरे पर्यशोभथाः कतिविधा कृपा केऽपि सर्वतः धृतदयोदयाः केचिदाश्रिते कतिचिदीदृशा मादृशेष्वपीत्यभिहितो भवान् वल्लवीजनैः अयि कुमारिका नैव शङ्क्यतां कठिनतामयि प्रेमकातरे मयि तु चेतसो वोनुवृत्तये कृतमिदं मयेत्यूचिवान् भवान् अयि निशम्यतां जीववल्लभाः प्रियतमो जनो नेदृशो मम तदिह रम्यतां रम्ययामिनी श्वनुपरोधमित्यालपो विभो इति गिराधिकं मोदमेदुरैः व्रजवधूजनैः साकमारमन् कलितकौतुको रासखेलने गुरुपुरीपते पाहि माङ्गदात् इति श्रीमन्नारायणीये गोपीनां भगवत्समागमादिवर्णनं नाम अष्टषष्टितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते 6th shloka, 3rd pada. मृदुकुचाम्बरैः Not mru. Not mru, Bhagini. Mru. Bha, rukara. Bhrudukuchambarai. Sorry. Okay. Bhrudukuchambarai. Right. Okay. 7th shloka, 4th pada. That continuous. Okay. You can recite 3rd and 4th.
कतिचिदीदृशा मादृशेष्वपीत्यभिहितो भवान् वल्लवी जनैः. Okay. The bhi Mahaprana was not heard. Even you can stress a little more. Okay. 10th shloka, third pada. Sorry, second pada. व्रजवधूजनैः साकमारमन्. That visarga rule was missing. Now you recited. Okay. That's it. धन्यवाद भगिनी. धन्यवादः. Namaste Bhagini. Namaste Veni. Shri Gurubhyo Namaha. Atha Srimannaраयणीयम् Ashtashashtitamam Dashakam Gopinam Bhagavat Samagamaadivarnanam Tava Vilokanat Krishna Gopika Janaha Pramada Sankulah Krishna Pankajekshana Amrutadharaya Krishna Sampluta iva Stimitataandaduh Krishna Tvat Purogataha Tadanukachana Krishna Tvat Karambujam Sapadi Grinhati Krishna Nirvishankitam Ghanapayodhare Krishna Sannidhayasa Pulaka Sauvruta Krishna Tasthushi Chiram Tava Vibho Para Krishna Komalam Bhujam Nijagalantare Krishna Paryaveshtayat Galasamudkatam Krishna Pranamarutam Pratinirundhati va Krishna Ati Harshula Apagatatrapa Krishna Kapi Kamini Apagatatrapa Krishna Kapi Kamini Tava Mukhambujat Krishna Puka Charvitam Pratigrihaya Tat Krishna Vaktra Pankaje Nidadhati Gata Krishna Purna Kamatam Vikaruno Vane Krishna Sauvihayamam Apagatosika Krishna Tvamiha Sprushet Iti Saroshaya Krishna Tavadekaya Sajalalochanam Krishna Vikshito Bhavan Iti Muda Kulaih Krishna Vallavi Janaihi Samamupagatah Krishna Yamune Tate Mrudukuchambarai Krishna Kalpitasane Sranubhasure Krishna Paryashobhataha Katividha Krupa Krishna Kepi Sarvataha Dhritadayodayah Krishna Kechidashrite Katichididrishah Krishna Madrisheshvapítyabhihito Bhavan Krishna Vallavi Janaihi Ai Kumarika Radhe Naiva Shankyatam Kathinata Mai Radhe Premakatare Mai tu Chetaso Radhe Onuvrittaye Kritamidam Mayeti Radhe Uchivan Bhavan Ai Nishamyatam Radhe Jiva Vallabhaha Priyatamo Jano Radhe Nidrusho Mama Tadiharamyatam Radhe Ramyayamini Shvanuparodhamiti Radhe Alapo Vibho Iti Giradhikam Radhe Iti Giradhikam Krishna Modame Duraihi Vrajavadhu Janai Krishna Sakamaraman Kalita Kautukah Krishna Rasa Khelane Guru Puri Pate Krishna Pahi Mangadat Iti Srimannarayaniye Gopinam Bhagavat Samagamadi Varnanan Nama Ashtashashtitamam Dashakam Samaptam Narayana Khila Guru Bhagavan Namaste
नारायणाखिलगुरो भगवन् नमस्ते. Recited Nagini. 6th shloka, 4th padalo. घृसृणभासुरे कृष्ण पर्यशोभताः. Right. Srunu you had recited. That's it. धन्यवादः भगिनी. धन्यवादः. नमस्ते भगिनी. नमस्ते भगिनी. अथ श्रीमन्नारायणीयम् अष्टषष्टितमं दशकं गोपीनां भगवत्समागमादिवर्णनम्. तव विलोकनात् कृष्णा गोपिका जनाः प्रमदसङ्कुलाः कृष्ण पङ्कजे क्षण. अमृतधारया कृष्ण सम्प्लुता इव सीमिततान्ददुः कृष्ण त्वत्पुरोगताः. तदनु काचन कृष्ण त्वत्कराम्बुजम् सपति गृह्णति कृष्णा निर्विशङ्कितम्. घनपयोधरे कृष्णा सन्निधाय सा पुलकसंवृता कृष्णा तस्थुषी चिरम्. तव विभो परा कृष्णा कोमलं भुजम् निजगलान्तरे कृष्णा पर्यवेष्टयत्. गलसमुद्गतं कृष्णा प्राणमारुतं प्रतिनिरुन्धतीव कृष्णा अतिहर्षुला. अपगतत्रपा कृष्णा कामिनी अपगतत्रपा कृष्णा कापि कामिनी. तव मुखाम्बुजात् कृष्णा पूगचर्वितम् प्रतिगृह्य तत् कृष्णा वक्त्रपङ्कजे. निदधति गता कृष्णा पूर्णकामता. विकरुणो वने कृष्णा संविहाय माम् अपगतोऽसि का कृष्णा त्वामिह स्पृशेत्. इति सरोषया कृष्णा तावदेकया सजललोचनं कृष्णा वीक्षितो भवान्. इति मुदाकुलैः कृष्णा वल्लभी जनैः सममुपागतः कृष्णा यामुने तटे. मृदुकुचाम्बरैः कृष्णा कल्पितासने घृसृणभासुरे कृष्णा पर्यशोभताः. कतिविधा कृपा कृष्णा केऽपि सर्वतः धृतदयोदयाः कृष्णा केचिदाश्रिते. कतिचिदीदृशाः कृष्णा मादृशेष्वपि इत्यभिहितो भवान् कृष्णा वल्लभी जनैः. अयि कुमारिका राधेर्व्या नैव शङ्क्यताम् कठिनता मयि राधे प्रेम कातरे. मयि तु चेतसो राधे वो नुवृत्तये कृतमिदन्मयेति राधे ऊचिवान् भवान्. अयि निशम्यतां राधे जीववल्लभा प्रियतमो जनो राधे नीदृशो मम. तदिह रम्यतां राधे रम्ययामनि तदिह रम्यतां रामे रम्ययामिनीष्वनुपरोधमिति राधे आलपो विभो. इति गिराधिकं कृष्णा मोदमेदुरैः व्रजवधूजनैः कृष्णा साकमारमन्. कलितकौतुकः कृष्णा रासखेलने गुरुपुरीपते कृष्णा पाहि मां गदात्. इति श्रीमन्नारायणीये गोपीनां भगवत्समागमादिवर्णनं नाम अष्टषष्टितमं दशकं समाप्तं. नारायणाखिलगुरो भगवन् नमस्ते. नारायणाखिलगुरो भगवन् नमस्ते.
Okay, bhai. Third shloka, fourth pada. प्रतिनिरुन्धतीव कृष्णा अतिहर्षुला Ati harshula, ati harshula. Ti, there was dirgha. Oh, Okay. Ati harshula. अतिहर्षुला. Okay. Fourth shloka, third pada. प्रतिगृह्य तत् कृष्णा वक्त्रपङ् In tat, ta is not dirgha. Pratigrihaya tat Krishna. Tat, you are saying it is sounding like dirgha. Okay. प्रतिगृह्य तत् कृष्णा वक्त्रपङ्कजे. Okay. Right. Eighth shloka, second pada. कठिनतामयी राधे प्रेम कातरे. My ye is not dirgha. Kathinata mayi radhe prema katare. My ye, you can take 1 second pause. Okay, for the tune. कठिनतामयी राधे प्रेम कातरे. Okay. Right. Ninth shloka, first pada. अयि निशम्यतां राधे जीववल्लभा. Bhaha, visarga is there. बाहा. अयि Visarga. निशम्यतां राधे जीववल्लभाः. Right. Third and fourth shloka, pada also, please repeat. तदिह रम्यतां राधे रम्ययामिनी यामिनीष्वनुपरोधमिति राधे आलपो विभो. Here also, after miti, you can take 1 second pause. Okay, ti, you will be adding dirgha otherwise. Wherever is it harasva followed by radhe, you can give 1 second pause. Slight pause. Ti, radhe alapo vidhu. Okay. Dhanyawad. धन्यवाद भगिनी. अथ श्रीमन्नारायणीयम् एकोनसप्ततितमं दशकम्. अथ श्रीमन्नारायणीयम् अष्टषष्टितमं दशकं गोपीनां भगवत्समागमाद्विवर्णनम्. तव विलोकनात् कृष्णा गोपिका जनाः प्रमदसङ्कुलाः कृष्णा पङ्कजेक्षण. अमृतधारया कृष्णा संप्लुता इव स्तिमिततान् Can you repeat the first shloka, Bhagini? तव विलोकनात् कृष्णा गोपिका. Nath Krishna. Nath. तव विलोकनात् कृष्णा गोपिका जनाः प्रमदसङ्कुलाः कृष्णा पङ्कजेक्षण. अमृतधारया कृष्णा संप्लुता इव स्तिमिततान् दधु कृष्णा त्वत्पुरोगताः. तदनु काचन कृष्णा त्वत्कराम्बुजम् सपति गृह्णति कृष्णा निर्विशङ्कितम्. घनपयोधरे कृष्णा सन्निधाय सा पुलकसंवृता कृष्णा तस्थुषी चिरम्. तव विभो परा कृष्णा कोमलं भुजम् निजगलान्तरे कृष्णा पर्यवेष्टयत्. गलसमुद्गतं कृष्णा प्राणमारुतम् प्रतिनिरुन्धतीव कृष्णा अतिहर्षुला. अपगतत्रपा कृष्णा कापि कामिनी तव मुखाम्बुजात् कृष्णा पूगचर्वितम्. प्रतिगृह्य तत् कृष्णा वक्त्रपङ्कजे निदधति गता कृष्णा पूर्णकामताम्. विकरुणो वने कृष्णा संविहाय माम् अपगतोऽसि का कृष्णा त्वामिह स्पृशेत्. इति सरोषया कृष्णा तावदेकया सजललोचनं कृष्णा वीक्षितो भवान्.
इति मुदाकुलैः कृष्णा वल्लवी जनैः सममुपागतः कृष्णा यामुने तटे मृदुकुचाम्बरैः कृष्णा कल्पितासने घुसृणुभासुरे कृष्णा पर्यशोभताः कतिविधा कृपा कृष्णा केऽपि सर्वतः धृतदयोदया कृष्णा केचिदाश्रिते कतिचिदीदृशः कृष्णा मादृशेष्वपीत्यभिहितो भवान् कृष्णा वल्लवी जनैः अयि कुमारिका राधे नैव शक्यताम् कठिनतामयि राधे प्रेमिकातरे प्रेमकातरे मयि तु चेतसो राधे वोनुवृत्तये कृतमिदं मयेति राधे ऊचिवान् भवान् अयि निशम्यतां राधे जीववल्लभाः प्रियतमो जनो राधे नेदृशो मम तदिह रम्यतां राधे रम्ययामिनीष्वनुपरोधमिति राधे आलपो विभो इति गिराधिकं कृष्णा मोदमेदुरैः व्रजवधूजनैः कृष्णा साकमारमन् कलितकौतुकः कृष्णा रासखेलने गुरुपुरीपते कृष्णा पाहि मां गदात् इति श्रीमन्नारायणीयं गोपीनां भगवत्समागमादिवर्णनं नाम अष्टषष्टितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते First shloka I gave you. Third shloka, fourth pada bhagini. प्रतिनिरुन्धतीव कृष्णा अतिहर्षुला Atiharshula, ti, don't add dirgha. अतिहर्षुला You'll get it with practice. Atiharshula. Fifth shloka, first pada. विकरुणो वने कृष्णा संविहाय माम् संविहाय विकरुणो वने कृष्णा संविहाय माम् Sixth shloka, fourth pada. घुसृणुभासुरे कृष्णा पर्यशोभताः Seventh shloka, fourth pada. त्यभिहितो भवान् कृष्णा वल्लवी जनैः Sorry, can you recite third and fourth pada together? कतिचिदीदृशाः कृष्णा मादृशेष्वपीत्यभिहितो भवान् कृष्णा वल्लवी जनैः That Sha Dirgha was missing. Now you got it. Okay. Dhanyavad. Vashni Bhagini. नमस्ते भगिनी. Namaste Bhagini. अथ श्रीमन्नारायणीयम् अष्टषष्टितमं दशकं गोपीनां भगवत्समागमादिवर्णनम् तव विलोकनात् कृष्णा गोपिका जनाः प्रमदसङ्कुलाः कृष्णा पङ्कजे क्षण अमृतधारया कृष्णा सम्प्लुता इव स्तिमिततान् दधुः कृष्णा त्वत्पुरोगताः तदनु काचन कृष्णा त्वत्कराम्बुजम् सपदि गृह्णति कृष्णा निर्विशङ्कितम्
घनपयोधरे कृष्णा सन्निधाय सा पुलकसंवृता कृष्णा तत्फुषीचिरम् तव विभो परा कृष्णा कोमलं भुजम् निजगलान्तरे कृष्णा पर्यवेष्टयत् गलसमुद्गतं कृष्णा प्राणमारुतं प्रतिनिरुन्धतीव कृष्णा अतिहर्षुला अपगतत्रपा कृष्णा कापि कामिनी तव मुखाम्बुजात् कृष्णा पूगचर्वितम् प्रतिगृह्य तत् कृष्णा वक्त्रपङ्कजे निदधति गता कृष्णा पूर्णकामताम् विकीर्णो वने कृष्णा सविहाय माम् अपगतोऽसि का कृष्णा त्वामिह स्पृशेत् इति सरोपया कृष्णा तावदेकया सजललोचनं कृष्णा वीक्षितो भवान् इति मुदाकुलैः कृष्णा वल्लवीजनैः सममुपागतः कृष्णा यामुने तटे मृदुकुचाम्बरैः कृष्णा कल्पितासने हृसृणभासुरे कृष्णा पर्यशोभथाः कतिविधा कृपा कृष्णा केऽपि सर्वतः धृतदयोदयाः कृष्णा केचिदाश्रिते कतिचिदीदृशाः कृष्णा मादृशेष्वपीत्यभिहितो भवान् कृष्णा वल्लवीजनैः अयि कुमारिका राधे नैव शङ्क्यताम् कठिनता मयि राधे प्रेम कातरे मयि तु चेतसो राधे वोऽनुवृत्तये कृतमिदं मयेति राधे ऊचिवान् भवान् अयि निशम्यतां राधे जीववल्लभाः प्रियतमो जनो राधे नेदृशो मम तदिह रम्यतां राधे रम्ययामिनीष्वनुपरोधमिति राधे आलपो विभो इति गिराधिकं कृष्णा मोदमेदुरैः व्रजवधूजनैः कृष्णा साकमारमन् कलितकौतुकः कृष्णा रासखेलने गुरुपुरापते कृष्णा पाहि माङ्गदात् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते धन्यवादः। Fifth shloka, third pada. इति सरोषया कृष्णा तावदेकया Saropaya you had recited. आं Fourth भगिनि। pada. सजललोचनं कृष्णा वीक्षितो भवान् Right. Sixth shloka, fourth pada. घुसृण्णभासुरे कृष्णा पर्यशोभथाः Shobhathaha. Okay. घुसृण्णभासुरे कृष्णा पर्यशोभथाः First time Ghrusruna you had recited, okay? That you should take care. Seventh shloka, first pada. कतिविधा कृपा कृष्णा केऽपि सर्वतः But now you recited correctly taha, but while you're reciting the entire shloka,
You're saying taha, you're dragging it. It sounds like dirgha. Okay. You should avoid that. Okay. 10th shloka, 4th pada. गुरुपुरापते कृष्णापा Gurupuripate. आमां गुरुपुरीपते कृष्णा पाहि मां गदात् ओके Right. Okay. धन्यवादः धन्यवादः. सुधा भगिनी. अथ श्रीमन्नारायणीयम् अष्टषष्टितमं दशकम् गोपीनां भगवत्समागमादिवर्णनम् तव विलोकनात् कृष्णा गोपिका जनाः प्रमदसङ्कुलाः कृष्णा पङ्कजेक्षण अमृतधारया कृष्णा सम्प्लुता इव स्तिमिततां ददुः कृष्णा त्वत्पुरोगताः तदनु काचन कृष्णा त्वत्कराम्बुजम् सपदि गृह्णति कृष्णा निर्विशङ्कितम् घनपयोधरे कृष्णा सन्निधाय सा पुलकसंवृता कृष्णा तस्तुषीचिरम् तव विभो परा कृष्णा कोमलं भुजम् निजगलान्तरे कृष्णा पर्यवेष्टयत् गलसमुद्गतं कृष्णा प्राणमारुतं प्रतिनिरुन्धतीव कृष्णा प्रतिनिरुन्धती इव कृष्णा अतिहर्षुला अपगतत्रपा कापि कामिनी अपगतत्रपा कृष्णा कापि कामिनी तव मुखाम्बुजात् कृष्णा पूगचर्वितम् प्रतिगृह्यत कृष्णा वक्त्रपङ्कजे निदधति गता कृष्णा पूर्णकामताम् विकरुणो वने कृष्णा सौविहाय माम् अपगतेऽसिका कृष्णा त्वामिह स्पृशेत् इति सरोषया कृष्णा तावदेकया सजललोचनं कृष्णा वीक्षितो भवान् इति मुदाकुलैर्कृष्णा वल्लवी जनैः सममुपागतो कृष्णा यामुने तटे मृदुकुचाम्बरैः कृष्णा कल्पितासने गुसृणः बासुरे कृष्णा पर्यशोभताः कतिविधा कृपा कृष्णा केऽपि सर्वतः धृतदयोदयाः कृष्णा केचिदाश्रिते कतिचिदीदृशा कृष्णा मादृशेष्वपि त्यभिहितो भवान् कृष्णा वल्लवी जनैः अयि कुमारिका राधे नैव शङ्क्यताम् कठिनतामयि राधे प्रेम कातरे मयि तु चेतसा राधे वोऽनुवृत्तये कृतमिदं मये राधे यूचिवान् भवान् अयि निशम्यतां राधे जीववल्लभाः प्रियतमो जनाः राधे नीदृशो मम तदिह रम्यतां राधे रम्ययामिनीष्वनुपरोधमे आलपो विभो इति गिराधिकं कृष्णा मोदमेधुरैः व्रजवधूजनैः कृष्णा साकमारमन् कलितकौतुकः कृष्णा रासकेलने
गुरुपुरीपते पाहि गुरुपुरीपते कृष्णा पाहि माङ्गदात् इति नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते of practice. Lack of Yeah. practice. Third shloka, fourth pada bhagini. प्रतिनिरुन्धतीव Hmm. प्रतिनिरुन्धतीव कृष्णा अतिहर्षुला प्रतिनिरुन्धतीव कृष्णा अतिहर्षुला Correct. Dha is Mahaprana, Ti is not Mahaprana. That is getting exchanged. प्रतिनिरुन्धती कृष्ण प्रतिनिरुन्धतीव कृष्णा अतिहर्षुला Right. You can practice this. Okay. Then fourth shloka, third pada. प्रतिगृह्य तत् कृष्णा Don't say tat. Ta will sound like dirgha. Pratigrihaya tat Krishna. Tat. Not tat. प्रतिगृह्य तत् कृष्णा वक्रपङ्कजे Vaktra. Vaktra. प्रतिगृह्य तत् कृष्णा वक्त्रपङ्कजे Right. Then fifth shloka, second pada. अपगतोऽसि का कृष्णा त्वाम् अपगतोऽसि का कृष्णा त्वामिह स्पृशेत् Okay. Sixth shloka, first pada. इति मुदा कुलैर्कृष्णा Laih वल्लवी Krishna. Not Lair Krishna. Laih Krishna. Half. इति मुदा कुलैः कृष्णा वल्लवी जनैः Seventh shloka, third pada. कतिचिदीदृशा कृष्णा मादृश Didrishah Krishna again. Visarga. कतिचिदीदृशाः कृष्णा मादृशेष्वपि Eighth shloka, second pada. कठिनतामयि कृष्णा प्रेम Radhe. कातरे Radhe Prema Katare. sorry Eighth shloka, fourth pada. कृतमिदं मयेति राधेयूचिवान् भवान् Okay. The T you had added dirgha. Then ninth shloka, second pada. प्रियतमो जना प्रियतमो जनो कृष्णाने दृशो Radhe. Eighth and ninth shloka, both are Radhe. प्रियतमो जनो राधेने दृशो मम Okay. No, you had added Visarga previously. Now ninth shloka, fourth pada. You can recite third and fourth if you want. तदिह रम्यतां राधे रम्ययामिनी Shvanuparo. तदिह रम्यतां राधे रम्ययामिनी Miti. रम्ययामिनी श्वनुपरोधमिति राधेया आलपो विभो Shvanuparodhamiti radheyalapo vibho. Okay. स्वनुपरोधमिति राधेयालपो विभो 10th shloka, third pada. ललितकौतुकः कृष्णारासखेलने
तत् खे महाप्राणवस्मिन्. Okay. Okay, that's it, भगिनी. धन्यवादः. धन्यवादः. धन्यवादः भगिनी. धन्यवादः.